తిరుమల శ్రీవారి ఆలయమునందు కళ్యాణోత్సవ సేవకు పాల్గొన్నటువంటి గృహస్థులందరికీ కూడా ఇప్పుడు కళ్యాణోత్సవ సేవా సంకల్పం చెప్పబడుతుంది. అందరూ చేతులు జోడించి స్వామివారి పాదాలని శరణు కోరుతూ సంకల్పం శ్రద్ధగా పలకాలి. శ్రీహకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये. श्री गोविंद गोविंद गोविंद. अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे वेंकटाचले कल्याण मंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सव कर्मांगम अस्या यजमानस्य. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామి వారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं सत्संतान सौभाग्य सिद्ध्यर्थं राजद्वारे राजमुखी सर्व अनुकूल सिद्ध्यर्थं श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवं श्री वैखानस भगवच्छास्त्र मार्गेण आचार्य मुखेन अहं कारयिष्ये. सर्वं श्री श्रीनिवास अर्पणमस्तु.
జ్ఞాత్వా భగవత్కర్మ కరిష్యామి తద్భగవా ననో మన్యతాం ప్రాణానాయమ్యాం अस्येवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनीलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यकर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरणशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धिपुण्याहवाचनाक्यकर्मकरिष्टन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाक्यकर्मणि तरङ्गकरकाराधनं करिष्ये ओम धाराजरप्तश्रमाण शेषधरत्तरिच्च परिपूरितेषे अपोभे गृह्णन् प्रतिमाटकिष्ये कृणोमि दत्ताकं सिद्धरकं सिद्धर्मा निरमापश्यमा शिवतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये देशदम्बरणेन हस्त्रं यज्ञया पाठापितरा पुत्रा तेभ्यो न इन्द्रस्य विदोद विश्वे देवामञ्जन्वरतस्वस्य अस्मिन् कुम्भे ओं वरुणमावाहयामि प्रजेतसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि हाजमनीयं समर्पयामि वरुणाय नमः प्रजेतसे नमः रक्ताम्बरधराय नमः यादस्पतये नमः वरुणाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे प्राजहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि विश्वक्सेन आराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहटिकसमन्वितं जगापतिं शृङ्गकेतुं सुपुष्पप्रवाहनं पूर्वाषाढोत्तमं देवं दक्षिणामुखमर्चयेत् आग्नेयो यस्मात् जामहे त्वा विश्वे सदात्मं हितो न शम्भो मयि राजन्देशो दनिधत्तां प्रेष्यामदेशो विवधानामनादर्यामे सस्तान्दनिदान् दधात् पद्माकारमण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुवायनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपति जगा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुवायिने नमः सूत्रवत्यै नमः जयायै नमः सूत्रवते जगा समेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद् राजोपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रसमाप्तिदा कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिः अनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापतिप्रियतां प्रियतां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि हतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा नदधे पदं समूढमस्य वागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य इत्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुरातरं तद्विप्रासोऽपि पुण्यपूजाग्रवागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्तुरस्य द्रविणोदास्तनरस्य प्रियं सते द्रविणोदा वीणपदेमिषन्नो द्रविणोधारासते दीर्घमायुः भद्रं कर्णे विस्तृणयामदेवा भद्रं पश्येमाक्षभिर्यदित्राः स्तनैरङ्गैः स्तुष्टुवागं सस्तनो भर्गशेव देवहितं जदायुः शतमिन्नशरदो अन्त्यदेवागित्रानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारे शतायुक्तन्तोः अतिर्द्यौरतिरन्तरिक्षमतिर्माता सपिता सपुत्रः विश्वे देवा अतिथिः पञ्चजना अतिर्जातमतिर्जनित्वं यत्पुण्यं नक्षत्रं दत्पत्कुर्वीतोपव्युषम् यदा वै सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेत यत्कारी स्यात् पुण्याः एव कृते ओं भूः भूर्भुवस्वराम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृत्तस्रवा स्वस्ति न पूषा विश्वमेधाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधात् पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं स्वस्तिं भवन्तो भ्रवन्तु कर्मणि स्वस्ति कर्मणि स्वस्ति कर्मणि स्वस्ति रुद्ध्यास्म हव्ये नमसोपसत्या मित्रं देवं मित्रधेयिन्नो अस्तु अनुराधान हविना वर्धयन्तः सतञ्जीवेम सरतः समीराः पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं वृद्धिं भवन्तो भ्रवन्तु कर्मर्ध्यतां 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 वृद्धिः
समृद्धिः पुण्याहं समृद्धिः अपोहिष्टामयो भवस्थानपूर्त्यै तथादन महेरणायतिक्षसे न्योपश्यमतमोरसस्तस्य भारयतेहनः उषतीर्पमातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मः आपो जनयथा जनः ओम पवमानस्वर्जनः पवित्रेण विजर्षणिः यः पोता सपनातमा पुनन्तु मा देवजनाः पुनन्तु मनमोधिया पुनन्तु विश्वायमः जातवेदः पवित्रपदे पवित्रेण मनाहिमा शुक्रेण देवदीत्यदे अग्ने कृत्वा कृतो कुम्रणे यत्ते पवित्रमर्चिषि अग्ने वितनमन्तरा ब्रह्मणेन पुनीमहे बुभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्ये पक्वे स्तनवो वेदपृष्ठाः तया वदन्तस्तमार्त्येष वजगस्यामपतयोरीणां वैश्वानरो रश्मिभिर्मा पुनात् द्वादः प्राणिनी शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः अर्धावनी यज्ञे मा पुनीतां बृहद्भिः समितस्त्रुभिः वरिशिष्टैर्ते वमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी रुध्येति नऋषिभिः सम्भृतकं रसं सर्वकं सपूतमश्नादि सुधिरं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिरमधोदकं पावमानी स्वस्त्यजनीः सुदुःखाहि पयस्वतीः ऋषिभिः सम्भृतो रसा ब्रह्मणेश्वमृतकं हितं पावमानीर्तिशन्तनः इमं लोकमथा अमं कामान् साधयन्तुनः देवीर्देवैः समाभृताः पावमानी स्वस्त्यजनीः सुदुःखाहि घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शुतोत्यामकं हिरण्मयं तेन ब्रह्मविदोमयं पूतं ब्रह्म पुनीमहे इंद्रस्वनीति सहमा पुनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रमृणाभिपुनातमा जातवेदा मूर्जयन्त्या पुनात् तच्छंयोरावृणीमहे गातिं यज्ञाय गातिं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः प्रात्यां दिशि देवार्त्वजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां प्रतीत्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीत्यां दिश्याप वोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अतोधराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महदो महीयान् आत्मा गुहायां निहितो शिरन्तोः तमकृतुम्बस्य दिवेतशोको धातु प्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त दिक्माः सप्त इमे लोका येषु चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्मात् स्किन्दन्ते सिन्धवः स्वरूपाः तस्य विश्वावोषधोरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पतेः कवीनां प्रजर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागस्पतिर्वना नागं सोमः पवित्रमत्येति रेभन्ने अजामेकां लोहितशुक्लकृष्णां भक्मीं प्रजां जनयन्तीकं स्वरूपाम् अजोक्येको च शमानो नुसेति जहात्येनां भुक्तभोगामजोऽन्यः हगंसश्च षट्वसरन्तरिक्षसद्धोता वे दिशदतिथिर्दुरो नसते ऋषत्वा रसदृतप्यो मसदब्जा गोजा अर्तजा अत्रिजा अर्तं बृहत् वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशगामि शोभनार्थं क्षेमाय पुनरागमनाय च
శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాక్యంజగ్రమణి ప్రతిశరబంధన దేవతారాధనం కరిష్యే. ఓం యమర్పయంతి మణయో హవిర్యోజో హిడానర్విబుధా విరాజన్నే తమ్మయ దోషాయస్యాననాగ్నం విపినా నిపతంతు. ఓం శేషమావాహయామి, సహస్రహీనుషమావాహయామి, అనంతమావాహయామి, నాగరాజమావాహయామి. రక్షాసూత్ర అధిష్టాన దేవతాభ్యో నమః. శేషాయ నమః. ఆసనం సమర్పయామి. శేషాయ నమః. పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆచమనీయం సమర్పయామి, గుడోపహారం నివేదయామి, తాంబూలం సమర్పయామి, సర్వోపచారాన్ సమర్పయామి. ఓం స్వస్తి नो मिमेतामश्विना भगः स्वस्ति देव्यतीतर नर्वणाः स्वस्ति भूषा असूरो दधातुनः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमपप्रवामहे स्वस्ति भवान् जगस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवावं त्रिभुवस्वस्तये स्वस्ति नो रुद्रः पात्रं भासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति मन्धामनुचरेम सूर्याचन्द्रमसा विवा पुनर्दधताज्ञादाजानदा संगामेमहि स्वस्त्यजानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहत्यशोणावामिवारोहेम अम्भोमुचा माङ्गिरा संगयं च स्वस्त्यात्रेयं मनासा चदार्क्ष्यम् प्रजातपानिशरणं प्रपद्ये स्वस्तिशं बाधे स्वभायन्नो अस्ते शुभागुं शुभाम्.
स्वामिनः वैवाहिक महोत्सवाक्यक्रमणे उपासनाग्नो अग्नि प्रतिष्ठापनं करिष्ये ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते इन्द्रशुद्धो न आगहि शुद्धः शुद्धाभिरोधिमिः शुद्धार्यं निधार्य शुद्धो ममत्ति सौम्यः इन्द्रशुद्धो हिनोर्यं शुद्धो रुद्राणि दाशिनी शुद्धो वृत्राणि चक्रसे शुद्धो वाजं शिराशिनी मयि देवाद्रविणवाजिवन्तां मय्यासीरस्तमयि देवहूतिः होता रावणशन्त पूर्वेरस्तास्यामद्रवा सुवीराः मक्यं जगन्तं भयान हव्याकोति सत्यामन सोमे अस्ते ये नोमानिकाङ्कतमच्चनाहं विश्वे देवासो नाधिभोजदामे देवी शरण्मे रणक्रणोत विश्वे देवास हवीर्यत्थं माहास्महि प्रजगामातरभिर्माधामत्वसरे ओमराजन् जातवेदो भवनस्य नेतजिहसिञ्च तपसो यज्ञनिष्यते अग्निमश्वत्थादिहव्यवाहकं शिवे गर्भाञ्जनगन्योमयो भूः घृतप्रदेको कृतयो निरग्निकृतैः समिद्धो कृतमस्यान्नम् घृतपृषस्त्वाजनितो वहन्ति घृतं पिबन् सुगिदाचक्षुदेवानि अतितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् विषीमतस्तुरुचो वेन आवः समुद्धनया पुपमा अस्य पिष्ठा सतश्च यो नमसतश्च विवः ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः आसनं सोमो धेनुकं सोमो अर्वन्तमाशकं सोमो वीरङ्करमञ्जं दधाते साधन्यं विदत्यकं सभेगं तिस्रवणं योदराच तस्मै ॐ भूः सोममावाहयामि ॐ भुवर्यज्ञाङ्कमावाहयामि भोगं सपरिन्दमावाहयामि ॐ भूर्भुवस्वस्तिन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तर्हीनागं सुहृदां यत्रलोकस्तत्रेमं यज्ञं ओम प्रोक्ष्या सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वं नागस्य पृष्ठे यजमानोऽस्तु सप्तर्हीनागं सुहृदां यत्र नागस्तत्रेमं यज्ञं यजमानं च धीः ओम प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वाजपूते स्तो विष्णो मनसा भूते स्तो यज्ञस्य पावने स्तः परशरस पवित्रे स्तो वैष्णव्यो देवसविदप्रसवपनाक्षत्रेण पवित्रेण वधो सूर्यस्य रश्मिभिरापो देवीरग्रे पोक्रियं यज्ञं नयताग्रे यज्ञपतिन्धत्त युष्मानिन्द्रो वृणीतपुत्रतूर्ये यूयमिन्द्रमवृणीर्धं वृत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यानारायणमावाहयामि ब्रह्मण्णपप्रणेष्यामि गिरमानवाचं यच्छा प्रणय देवतावर्धयित्वं नागस्य पुष्टेयमानोऽस्ते सप्तर्षीनागं सुकृतां यत्रलोकस्तत्रेमं यज्ञं यजमानं च धेः ॐ प्रणया सोमापप्रणेष्यामि गिरमानवाचं यच्छा प्रणय यज्ञं देवतावर्धयित्वं नागस्य पुष्टेयमानोऽस्ते सप्तर्षीनागं सुकृतां यत्रलोकस्तत्रेमं यज्ञं यजमानं च धेः ॐ प्रणया कोमप्रणयितसमप्रणयित्वापो देवी प्रणयानि यज्ञं सुखं साधयन्तनः इदं वदन्ति कृतपट्टापदागसहस्रपोषं चरीः प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुदावाहयामि रुद्राणावाहयामि अपवपस्पृश्यां श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवत विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिर्ष्णिर्वपामि ब्रह्मणेर्ष्णिर्वपामि इन्द्रागिर्ष्णिर्वपामि अग्नयेर्ष्णिर्वपामि सोमागिर्ष्णिर्वपामि अग्नयेर्ष्णिर्वपामि सोमागिर्ष्णिर्वपामि अग्निशोमाभ्यां दृष्टिर्वपामि प्रजापतिर्ष्णिर्वपामि ब्रह्मणेर्ष्णिर्वपामि इन्द्रागिर्ष्णिर्वपामि वसुभ्योर्ष्णिर्वपामि मरुद्भ्योर्ष्णिर्वपामि रुद्रेभ्योर्ष्णिर्वपामि अपवपस्पस्या श्रीमहाविष्णुवेर्ष्णिर्वपामि बृहस्पतयेर्ष्णिर्वपामि मित्रागिर्ष्णिर्वपामि वरुणागिर्ष्णिर्वपामि आदित्येभ्योर्ष्णिर्वपामि अस्मिभ्यां दृष्टिर्वपामि पूष्णेर्ष्णिर्वपामि कक्षागिर्ष्णिर्वपामि कक्षदेवतसोमागिर्ष्णिर्वपामि औपासनयज्ञागिर्ष्णिर्वपामि यज्ञदेवत विश्वेभ्यो देवेभ्यो ज्येष्ठनिर्वपामि सर्वदेवेभ्यो दृष्टिर्वपामि राज्यं तृप्यतिस्रयामि जलं तृप्यतिस्रयामि अग्ने द्योदर्शि समिदस्य स्वाहा अमृतमशवारुणमसि अंतरितकं रक्षान्तरितारातयः प्रतिष्ठकं रक्ष प्रतिष्ठारातयः चित्तदिस्थापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः वाक्पतिस्थापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः देवस्नादिपदापनात् तच्छित्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्या अक्षता आच्या चरुभिः इमामे अग्निष्टकाधेनवः सन्त्वेका च शतं च सहस्रं च युतं च नियतं च
अर्पुदं च समुद्रस्य मध्यञ्चान्तस्य परार्तस्य मामे अग्नैष्टगाधे नमः सन्ते इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदसे नमः जराप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसमेतः प्रसुभा षष्टिशतसहस्राण्यमक्षयमर्पुतमानय अयन्त यद्म आत्मा जातवेदस्ते नेत्यस्वभर्तस्वजेतभर्तकिदास्मान् प्रजया पशुभिर्ब्रह्मवच्चसेनान्नाद्येन समेधाय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यागु स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपभूपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्यागु स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदेवता विष्णुभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्य ओं भू स्वाहा ओं भव स्वाहा भुगुं सुभ स्वाहा ओं भूर्भुवः स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री भूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यकर्मणि उपासनाग्नुवाघारान्ते स्वरमन्त्र अक्षरक्रिया दोष प्रायश्चित्तार्थमतो देवादि षट्वैष्णवहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसमेतः प्रसुभा ओम अतो देवा अवन्तनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभे स्वाहा इदं विष्णुर्विक्रमे त्रिधानदधे पदं समूढमस्य मागं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतो व्रतानि पुष्पहे इन्द्रस्य इत्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुणादर्ग स्वाहा तद्विप्रासोऽपि पञ्चमोजाग्रवाकं सस्यमिन्धरे विष्णोर्यत्परमं पदक स्वाहा ओं भू स्वाहा ओं भव स्वाहा भोगुं सुभ स्वाहा ओं भूर्भुवः सुभ स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः ఆడరు పాడరు అప్సరో గణము ఆడరు పాడరు అప్సరో గణము వీడే మూలిందరో విభవము నేడు వీడే మూలిందరో విభవము నేడు ఆడరు పాడరు అప్సరో గణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరో గణము ఆడరు పాడరు అప్సరో గణము కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే తెమలుచు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గల దేవతలు తెమలుచు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గల దేవతలు ఆడరు పాడరు అప్సరో గణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరో
కలయగలక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో కలయగలక్ష్మీ విభుని చిత్తమాకోతిం వాచ సత్యం ధీమహి పశూనాం రూపమన్నస్య యశస్రీ శ్రియతాం మయీ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః శ్రియమేవావరుంధే సీతే వాతే పునర్నిమేత్యాః క్షేమో వై రాష్ట్రస్య సీతో మాతా క్షేమమేవావరుంధే. ఓం శ్రుతస్మార్తాదికర్మణిఖిలం येन सूत्रितं तस्मै समस्तवेदार्थविदे विखनसे नमः. अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रयमाणस्य महाजलौकस्य मध्ये परिभ्रममानानाम् अनेककोटिब्रह्माण्डानां एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदं व्यक्ताख्य सप्तावरणीरावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्तास्तिदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोके भुवर्लोक सवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथोभागे महानालायमानस्य भनिराजस्य शेषस्य सहस्रभरामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिक्दण्डि शुण्डादण्डोत्तंभिते अमरावते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकापते यशोपतेत्यष्टदेवपुरी विराजते इन्द्राग्नियमनिर्दिवर्णवायुकुमेर ईशानाख्य अष्टलोकपालक परिपालिते लोकालोकाचलवलयिते लवनेक्षुसुरा सर्पितक्षेर सुप्तोदकाक्ष सप्तार्णव परिवृते जम्भूप्लक्ष कुशक्रौञ्च शाकशाल्मल पुष्पराक्ष सप्तत्वेपत्वेभिते माहेन्द्रमलय सख्य अदृक्षद्विन्ध्य पारियात्राख्य सप्तकुलपर्वत विराजिते भारतयं पुरुषहारीनावृतपत्राश्वकेतकमालक हिरण्यकर्मणक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकभस्ति पुन्नागगन्धर्व सौम्यवर्ण भरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसु यः जन्म निचायेत तत्क्षणपर्यन्तं बाल्ययौवनकौमारमार्थिके सुरहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्धं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाका लोहितधामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतनासेर्वर्षसहस्रावधाने एकैक तिलापकर्षणक्रमेण सर्वरास्यपकर्षण संहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगणीकृत अग्निष्टोम अतनात्राप्तोर्यामशान्तपनवाजपेय पुण्डरीकात्ममेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यपदमित्यर्विथ मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य परे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्री श्रीनिवास स्वामिनः श्रीविखनो मुनीन्द्रमदानसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्यमहर्षिभिः रिक्तगुह्यधर्मपुराण इतिहासकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये. ओम अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गकौमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखा भगवत शास्त्रोक्तमार्गेण आंगीन समारहस्पत्य भारद्वाजत्रकार्भेय प्रबलान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीन समारहस्पत्य भारद्वाजत्रकार्भेय प्रबलान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारण भूषस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यादिवशात् उत्पत्ति स्थितिलय कारण भूषस्य श्री महाविष्णोः परमासुदेवशर्मणः पौत्रस्य आंगीन समारहस्पत्य भारद्वाजत्रकार्भेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमणिगण विजृम्भित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीन समारहस्पत्य भारद्वाजत्रकार्भेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहारकेयूर दिव्याभरण भूषिताय दिव्यपीताम्बरधराय दिव्य
शोभिताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वाभाव लावण्य तेजोरुद्राकराय अखिल शाखाध्यायिनौ श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजुस्सामाधर्वण सकल वेदाध्यायिनी भार्गवत्स्यमन आप्तवान और्ववेदल पंजारुहेय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगा सम्मोहन संसेवित मादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनियां भृगो संकल्पतनयां उत्तर फल्गुनी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां दास्यामि ऋग्यजुस्सामाधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रगार्हेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसेवित मादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीं इमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालंकृतां सात्वीं सुशीलाय सुमेधसेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः मिमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्त अस्तु सुप्रतिष्ठितमस्तु।
ఓం ప్రజాపతి సోమగుం రాజా నమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అథః సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతవే కంఠే బధ్నామి శుభగే సాజీవ శరదశతం శ్రీదేవ్యై నమః మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు ఓం ప్రజాపతి సోమగుం రాజా నమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అథః సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతవే కంఠే బధ్నామి శుభగే రక్షధ్వం భువనత్రయం ధ్రువంతే రాజా వర్ణో ధ్రువంతే వో బృహస్పతిః ధ్రువంత ఇంద్రస్యాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం భూదేవ్యై నమః మాంగళ్యధారణ ముహూర్త సుముహూర్తో అస్తు సుప్రతిష్ఠితమస్తు. దేవుడొక్కడే మాకు దిక్కుగాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవ్వరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవ్వరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గోవింద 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 గోవింద. పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని రచలబడే మా గుట్టు రమణుల చేతబెట్టు గోవింద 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 గోవింద. రచలబడే మా గుట్టు రమణుల చేతబెట్టు అచ్చమై ఇందుకు పరిహరమేదు కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవ్వరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని. గాలిముట చిక్కితిమి కన్న చోటే తొక్కితిమి ఆలించి ఏమిటి వారమయ్యేమో కాని దేవసవిత ప్రసవ ఓం అగ్నేద ప్రథమో దేవతా నాగంసోస్య ప్రజామంజన మృత్యభాషాత్ తదయుగం రాజావరణో మంజదాం యథేక స్త్రీ పౌత్రమకన్నరో ధాత్ స్మః ఇమం మే వర్ణస్తు దేవమత్యాజమృతయ త్వమవస్సునాదికే స్మః తత్వాయామి బ్రహ్మణా వందమాన సదాచాస్తి ఇదమానో హవిర్భిః అహేడమానో వర్ణే హవోదృశకం సమాన ఆజ ప్రమోషి స్మః తన్నో అగ్నే వర్ణస్య విద్వాన్ దేవస్య హేడోపయాసతిష్ఠాః యజష్టో వన్హితమస్సోషడానో విశ్వాన్ ద్వేషాకం సప్రమమత్యస్మత్ స్మః
सत्वन्नो अग्ने मम भवते निर्दिष्ट अस्यापशतो विकृष्ट अवयक्ष्मण अमरणकं नृणानो वेहं रेकं सहबो नयेति स्वाहा तमग्ने अयास्या सन्मनसाहितः अयासन हव्यमोहिते जानो देहमे षट् स्वाहा ओम भू स्वाहा ओम भव स्वाहा ओम सव स्वाहा ओम भूर्भुवस्सुव स्वाहा अदितेन्वमकृस्ताः नमनेन्वमकृस्ताः सरस्वनेन्वमकृस्ताः देवसविदप्रासामीः श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यञ्चकर्मणि उपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुभा इमान् लाजानामित्यभिघार्या ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् यन्नार्युबभ्रूते लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधेनागुं रसेनोत्पद्यन्यस्य शुष्मेनोधस्ताममृतागुम् अन् विश्वाबुधत्वया वयं धाराबुधन्या इमा अतिगाहे महित्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् यन्नार्युबभ्रूते लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनागुं रसेनोत्पद्यन्यस्य शुष्मेनोधस्ताममृतागुम् अन् विश्वाबुधत्वया वयं धाराबुधन्या इमा अतिगाहे महित्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् यन्नार्युबभ्रूते लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनागुं रसेनोत्पद्यन्यस्य शुष्मेनोधस्ताममृतागुम् अन् विश्वाबुधत्वया वयं धाराबुधन्या इमा अतिगाहे महित्विषः ओम भू स्वाहा ओम भव स्वाहा ओम सुव स्वाहा ओम भूर्भुवस्सुव स्वाहा अदितेन्वमकृस्ताः नमतेन्वमकृस्ताः सरस्वतेन्वमकृस्ताः देवसविदप्रासामीः अस्य देवदेवसभूतो नारायणस्य श्री भूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवाख्यञ्चकर्मणि प्रो सर्व दोषप्रायश्चित्तार्थमतो देवादशत्वैष्टभौमं होष्ये अदितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुभा ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रिधा निदधेपदं समूढमस्यमागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो व्रतानि पुष्पशि इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुणादर्ग स्वाहा तद्विप्रासो विपन्यवोजः कृपाकं सस्यमिन्धते विष्णोर्यत्र मम पदक स्वाहा भू स्वाहा भव स्वाहा भोगं सव स्वाहा ओम भूर्भुवस्सुव स्वाहा अदितेन्वमकृस्ताः नमनेन्वमकृस्ताः सरस्वतेन्वमकृस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री भूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यञ्चकर्मणि उपासनाग्नौ कर्मसात् पुण्यार्थम् उपरिष्टादन्तो होमं होष्ये अदितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुभा यदस्य कर्मणोऽतिरेकं यत्वा न्यूनमहाकरम् अग्निश्चस्पृष्टकृत्वान् सर्वकुस्तिष्ठकं सहदङ्गरोतु स्वाहा अग्नये स्पृष्टकृते दुहदहुताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं देवतमस्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तुपदे नमो वास्तुपदये स्वाहा जन्म आत्मनो मिन्दा भूदग्निस्तत्पुनराहार्जातवेदावदृहणि स्वाहा पुनरग्निचक्षुरधातरेन्द्रो बृहस्पतिः पुनर्मे अस्मिनायवं चक्षुणादत्तमक्षो स्वाहा इष्टेभ्यः स्वाहा वचरनिष्टेभ्यः स्वाहा भेषन्तृत्यै स्वाहा कृत्यै स्वाहा दुराधी स्वाहा दैवीभ्यः स्वाहा तनूभ्यः स्वाहा रुद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा
येधोऽस्येधि श्रीमहि स्वाहा समितशतेजोषतेजोमयतेः स्वाहा यमस्य धीमहि मृत्योर्मेवाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मेवाहि स्वाहा सोमस्य धीमहि चित्तमेवाहि स्वाहा वायोर्धीमहि प्राणान्मेवाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मेवाहि स्वाहा सप्तने अग्ने सप्त सप्तनिक्मा सप्तर्षि सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यदन्त सप्तयो नीरामृत्वा कृतेन स्वाहा ततधान विद्वान् नष्टं कृतेन पूर्णमाहुतिञ्जो मिमनसा प्रजापतये स्वाहा अग्निर्भुक्तं वेदनभुक्तं जोर्भुक्तं प्रथमे भुक्तं वोषाधिवनस्पतिगन्धर्वाप्सरसश्चैव भुक्तं अग्निर्जैनं वेदज्जैनं ज्योर्जैनं प्रथमे जीर्णं वोषाधिवनस्पतिगन्धर्वाप्सरसश्चैव जीर्णं समन्दाम्बरहिरहविषा कृतेन समादित्येन समृद्भिः समिन्द्रेण विस्मेभिर्देवेभिरङ्क्तां दिव्यं नभो गच्छतु यत्स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप्यते आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो ज्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्तां वोषाधिवनस्पतिगन्धर्वाप्सरसश्चैव तृप्यन्तां मे दक्षिणतः पितरपिताः प्रपितामहाश्चाक्षीयमस्तु तृप्यन्ताम् अदितेन्वमकृस्ताः नमदेन्वमकृस्ताः सरस्वतेन्वमकृस्ताः देवसविदप्रासामीः आवाहन देवताभ्यो नमः यदा सुखं यदा स्थानं प्रवेशयामि पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णं मे भूयात् स्वाहा सर्वं मे भूयात् स्वाहा अक्षितमसि मामे ज्येष्ठाः वरशिष्टाकपरेष्टोग्रं वचो अपावधीन् त्वेषं वचो अपावधीक स्वाहा ऊर्ध्वं यज्ञं नयितं माजीकृतमत्र मेधामश्मन् पृथिव्या दिवो मा विष्णुवतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपणया दक्षिणतः परिधिमपणया उत्तरतः परिधिमपणया पश्चिमतो विष्णोः सुदनमसि दक्षिणतो विष्णोः सुदनमसि उत्तरतो विष्णोः सुदनमसि प्राच्यां विष्णोः सुदनमसि सर्वानन्यान् प्रसमोक्या ग्रन्थीन् विस्तृत्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पृषदयस्थदिवं गच्छततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः त्रयायुधं जपदग्नेः कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे दीर्घायुत्वाय बलाय शताय शतञ्च वर्चसे त्रयायुषम् वशिष्ठामयो भवस्तानपूर्जे तथा तनामहेरणाय दक्षिणे योमस्यमतमोरसस्तस्य भार्गते हनः उषतीर्ममातरः तस्मा अरङ्गमाममो यस्य क्षयाय जन्वथा आपो जनयथा जनः यत्ते अग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्ते अग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्ते अग्ने हरस्तेनाहं हरस्वी भूयासं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्य भ्राजो दधातु मंत्रहीनं क्रियाहीनं भक्तिहीनं भूतासन यकृदन्तमया देव परिपूर्णं ततस्तुते प्रायश्चित्तान्यशेषान् होमकर्मात्मकानि मयि तानि शेषामशेषाणां कृष्णानुस्मरणं परं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा स्थानं प्रवेशयामि निवेदयामि अग्निपुरुषाय नमः आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च सर्वं श्रीकृष्णार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి